नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायस्य समुद्धृतः 30तम श्लोकः अहमत्र पठामि। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। अथ श्लोकस्य पदच्छेदः। यः मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्य अहं न प्रणश्यति स च मे न प्रणश्यति। अनन्तरं श्लोकस्य अन्वयः। यः सर्वत्र मां पश्यति सर्वं च मयि पश्यति तस्य अहं न प्रणश्यामि स च मे न प्रणश्यति। अन्ते सारांशश्च। यः सर्वचराचरेषु परमात्मानं मां पश्यति सर्वचराचरान् मयि च पश्यति तस्य मां मम तमपि कदापि न पश्यति इति श्लोकस्य सारांशः। धन्यवादः।